श्रीगुरुभ्यो नमः। हरिः ओम्। अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षम् स बाह्याभ्यन्तरः शुचिः। पुण्डरीकाक्ष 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 आशम्य केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, सङ्कर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अथोक्षयाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। भूतोच्छाटनम् उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे। प्राणायामः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्सु वरोम्। सङ्कल्पः मम उपात्ता समस्तदुरितक्षयद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् शुभाभ्याम् शुभे शोभने अभ्युदयमुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योर्मध्यप्रदेशे शोभनगृहे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमान व्यावहारिकचान्द्रमानेन शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायाम् शुभतिथौ श्रीमान् गोत्रः शर्मा अहम् प्रातः सन्ध्याम् उपासिषे मार्जनम् आपोहिष्ठामयो भुवः तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसः तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय जिन्वथ आपो जनयथा जनः मन्त्रजलप्राशनम् सूर्यश्च मामन्युश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यत्रात्रिया पापमकारुषम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्ण्या रात्रिस्तरवलुम्पतु यत्किञ्चतुरिदम् मयि इदमहम् माममृतयोनौ सूर्ये ज्योतिषि जुहोमि स्वाहा मार्जनम् दधिक्रावण्णो अकारिषम् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्रणः योगुंसितारिषत् आपोहिष्ठामयो भुवः तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसः तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय जिन्वथ आपो जनयथा जनः हिरण्यवर्णाश्रुतयः पावकाः जातु जातः कश्यपो यास्मिन्द्रः अग्निया गर्भम् दधिरे विरूपास्तान आपश्यग्रस्यो न भवन्तु यासागुम् राजा वरुणो याति मध्ये दद्यानुते अपपश्यञ्जनानाम्
मधुश्च्युतः शुचयो या पावकाः तानः पश्यग्रस्यो न भवन्तु यातान् देवादिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीम् पयसोन्दन्ति शुक्रास्तानः पश्यग्रस्यो न भवन्तु शिवेन मा चक्षुषा पश्यतापशिवया अनुवोपस्पृशतत्वजम् मे सर्वागुम् अग्नेगुम् रक्षुषतो भुवे भोमयि वर्चो बलमोजो निधत्त द्रुपदादिवमुञ्चतु द्रुपदादिवेन्वमुचानः सिन्नस्नात्वेमलादिव भूतम् पवित्रेणेवाज्यम् आवश्युन्धन्तु मैनतः आचम्या अर्घ्यप्रदानम् पूर्वोक्त एवम् गुण विशेषण विशिष्टायाम् शुभतिथौ प्रातः सन्ध्या अर्घ्यप्रदानम् करिष्ये ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् प्रदक्षिणम् उद्यन्तमस्नयन्तमादित्यमभिध्यायन् कुर्वन् ब्राह्मणो विद्वान् सकलम् भद्रमश्नुते अथवादित्यो ब्रह्मेति ब्रह्मैव तन् ब्रह्माव्येति य एवम् वेद अथवादित्यो ब्रह्मा सन्ध्याङ्गदर्पणम् आगम्य मम उपात्ता समस्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्याङ्गदर्पणम् करिष्ये सन्ध्याम् दर्पयामि गायत्रीम् दर्पयामि ब्राह्मीम् दर्पयामि निमृतीम् दर्पयामि गायत्री आवाहनम् ओमित्येकाक्षरम् ब्रह्मा अग्निर्देवता ब्रह्म इत्यारुषम् गायत्रम् छन्दम् परमात्मम् स्वरूपम् सायुज्यम् विनियोगम् आयातु वरदा देवी अक्षरम् ब्रह्म संहितम् गायत्रीम् छन्दताम् पादेदम् ब्रह्म जुषस्व मे यदह्नात् कुरुते पापम् तदह्नात् प्रतिमुच्यते यद्रात्र्यात् कुरुते पापम् तद्रात्र्यात् प्रतिमुच्यते सर्ववर्णे महादेवि सन्ध्या विद्ये सरस्वती ओजोऽसि सहोऽसि बलमसि प्राजोऽसि देवानाम् धामनामासि विश्वमसि विश्वायुः सर्वमसि सर्वायुरभिभूरो गायत्रीमावाहयामि सावित्रीमावाहयामि सरस्वतीमावाहयामि छन्दर्षीणावाहयामि श्रियमावाहयामि गायत्र्या गायत्री छन्दो विश्वामित्रऋषिः सविता देवताग्निर्मुखम् ब्रह्मा शिरो विष्णुर्हृदयगम् रुद्रशिखा पृथिवी योनिः प्राणापानव्यानोदानसमाना सुप्राणा श्वेतवर्णा साङ्ख्यायनतगोत्रा गायत्री चतुर्विंशत्यक्षरा त्रिपदा चक्षुक्षिः पञ्चशीर्षोपनयने विनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्सु वरोम् आगम्य गायत्री जपसङ्कल्पः मम उपात्ता समस्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्याङ्गगायत्री महामन्त्रजपम् करिष्ये करन्यासः ॐ तत्सवितुः ब्रह्मात्मने अङ्गुष्ठाभ्याम् नमः वरेण्यम् विष्णवात्मने तर्जनीभ्याम् नमः भर्गो देवस्य रुद्रात्मने मध्यमाभ्याम् नमः धीमहि सत्यात्मने अनामिकाभ्याम् नमः धियो यो नः ज्ञानात्मने कनिष्ठिकाभ्याम् नमः प्रचोदयात् सर्वात्मने करतलकरपृष्ठाभ्याम् नमः अङ्गन्यासः ॐ तत्सवितुः ब्रह्मात्मने हृदयाय नमः वरेण्यम् विष्णवात्मने शिरसे स्वाहा भर्गो देवस्य रुद्रात्मने शिखायै वषट्
धीमहि सत्यात्मने कवचाय हुम् धियो यो नः ज्ञानात्मने नेत्रत्रयाय भूषट् प्रचोदयात् सर्वात्मने अस्त्राय फट् भूर्भुवस्सुवरोमिति दिक्पन्थः ध्यानम् मुक्ता विद्रुमहे मनीलधवलच्छायैर्मुखे स्त्रीक्षणैः युक्तामिन्दुनिबद्धरत्नमकुटाम् तत्त्वार्थवर्णात्मिकाम् गायत्रीम् वरदाभयाङ्कुशकशाः शुभ्रङ्गवालङ्गदाम् शङ्खम् चक्रमथारविन्दयुगलम् हस्तैर्वहन्तीम् भजे मुद्राप्रदर्शनम् सुमुखम् सम्पुटम् चैव विततम् विस्तृतम् तथा द्विमुखम् त्रिमुखम् चैव चतुः पञ्चमुखम् तथा षण्मुखोऽथो मुखम् चैव व्यापकाञ्जलिकम् तथा शकटम् यमपाशम् च ग्रथितम् सम्मुखोन्मुखम् प्रलम्बम् मुष्टिकम् चैव मत्स्यः कूर्मो वराहकम् सिंहाक्रान्तम् महाक्रान्तम् मुद्गरम् वल्लवम् तथा चतुर्विंशतिमुद्रा वै गायत्र्या सुप्रतिष्ठिताः यो देवः सवितास्माकम् धियो धर्मादिगोचराः प्रेरयेत्तस्य यद्भर्गस्तद्वरेण्यमुपास्महे गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अथ गायत्री महामन्त्रजपः ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः
तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् तत्सब्रह्मार्पणमस्तु जपावसानम् आचम्या मम उपात्ता समस्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्याङ्गगायत्री महामन्त्रजपावसानम् करिष्ये करन्यासः ॐ तत्सवितुः ब्रह्मात्मने अङ्गुष्ठाभ्याम् नमः वरेण्यम् विष्णवात्मने तर्जनीभ्याम् नमः भर्गो देवस्य रुद्रात्मने मध्यमाभ्याम् नमः धीमहि सत्यात्मने अनामिकाभ्याम् नमः धियो यो नः ज्ञानात्मने कनिष्ठिकाभ्याम् नमः प्रचोदयात् सर्वात्मने करतलकरपृष्ठाभ्याम् नमः अङ्गन्यासः ॐ तत्सवितुः ब्रह्मात्मने हृदयाय नमः वरेण्यम् विष्णवात्मने शिरसे स्वाहा भर्गो देवस्य रुद्रात्मने शिखायै वषट् धीमहि सत्यात्मने कवचाय हुम् धियो यो नः ज्ञानात्मने नेत्रत्रयाय भूषट् प्रचोदयात् सर्वात्मने अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्विमोकः ध्यानम् मुक्ता विद्रुमहे मनीलधवलच्छायैर्मुखे स्त्रीक्षणैः युक्तामिन्दुनिबद्धरत्नमकुटाम् तत्त्वार्थवर्णात्मिकाम् गायत्रीम् वरदाभयाङ्कुशकशाः शुभ्रम् गवालङ्गदाम् शङ्खम् चक्रमथारविन्दयुगलम् हस्तैर्वहन्तीम् भजे सुरभिज्ञानचक्रे च योनिः कूर्मोऽथ पङ्कजम् लिङ्गम् निर्याणमुद्रा च अष्टमुद्रा प्रकीर्तिताः यो देवः सवितास्माकम् धियो धर्मादिगोचराः प्रेरयेत्तस्य यद्भर्गस्तद्वरेण्यमुपास्महे गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः तत्सद्ब्रह्मार्पणमस्तु प्रातः सूर्योपस्थानम् मित्रस्य दर्शने धृतश्रवो देवस्य तानसिम् सत्यम् चित्रश्रवस्तमम् मित्रो जनानुयातयति प्रजानन् मित्रोदाधार पृथिवीमुदद्याम् मित्रः कृष्णेन निमिषाभिचस्ते सत्याय हव्यम् कृतवद्विधेम प्रसमित्रमत्तो अस्तु प्रयस्वान् यस्त आदित्यतिक्षति व्रतेन न हन्यते न जीयते त्वोतो नैन मगुंहो अश्नोत्यन्दितो न दूरात् दिक्नमस्कारः नमः प्राच्यै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः दक्षिणायै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः प्रतीच्यै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः उदीच्यै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः ऊर्ध्वायै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः अधरायै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः अवान्तरायै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः मुनिनमस्कारः नमो गङ्गायमुनयोर्मध्ये एव सन्ति ते मे प्रसन्नात्मानश्चिरञ्जीविनम् वर्धयन्ति नमो गङ्गायमुनयोर्मुनिभ्यश्च नमो नमो गङ्गायमुनयोर्मुनिभ्यश्च नमः देवता नमस्कारः सन्ध्यायै नमः सावित्र्यै नमः गायत्र्यै नमः
सरस्वत्यै नमः सर्वाभ्यो देवताभ्यो नमः देवेभ्यो नमः ऋषिभ्यो नमः मुनिभ्यो नमः गुरुभ्यो नमः पितृभ्यो नमः कामोकारुषीर्नमो नमः मञ्जुलकारुषीर्नमो नमः पृथिव्यापस्तेजो वायुराकाशात् ॐ नमो भगवते वासुदेवाय यागुं सदा सर्वभूतानि चराणि स्थावराणि च सायं प्रातर्नमस्यन्ति सामासन्ध्या अभिरक्षतु शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयम् विष्णुर्विष्णोश्च हृदयगुं शिवः यथा शिवमयो विष्णुरेवम् विष्णुमयः शिवः यथान्तरम् न पश्यामि तथा मे स्वस्तिरायुषी नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः उत्तमे शिखरे जाते भूम्याम् पर्वतमूर्धनि ब्राह्मणेभ्योऽप्यनुज्ञाता गच्छदेवि यथा सुखम् स्तुतो मया वरदा वेदमाता प्रचोदयन्ती पवने द्विजाता आयुः पृथिव्याम् द्रविणम् ब्रह्मवर्चसम् मह्यम् दत्त्वा प्रजातम् ब्रह्मलोकम् नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः इदम् जावा पृथिवी सत्यमस्तु पितर्मातर्यदिहोपब्रुवेवाम् भूतम् देवानामवमे अवोभिः विद्याभेषम् रुचिनम् जीवदानम् आकाशात् पतितम् तोयम् यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवम् प्रति गच्छति सर्ववेदेषु यत्पुण्यम् सर्वतीर्थेषु यत्फलम् तत्फलम् पुरुषमाप्नोति स्तुत्वा देवम् जनार्दनम् वासनात् वासुदेवस्य वासितम् ते जगद्वयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु शर्मा अहम्भो अभिवादये आचम्या कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै श्रीमन्नारायणायेति समर्पयामि सर्वम् श्रीपरमेश्वरार्पणमस्तु।